शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानुशेषण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वा वेगं परायणं स्तुवन्तकं कमर्चान्त प्राप्नुयुर्मानवः शुभं। गोधर्म सर्वधर्माणां भवत परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः। तमेव सार्चयन्नित्यं भक्त्या पुरुषमव्ययं ययां स्तुवन् नमस्यं च यजमानस्तवमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाद्याक्षां स्तुवन्नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकानादां महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरार्चेन नराः परमम्यो महत्तेज परमम्यो महत्तपः परमम्यो महद्ब्रह्म परमम्य परायणं पवित्राणां पवित्रम्यो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां यव्यपित। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगाक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोराम्नां सहस्रं मे शृणु पापभयावहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतां सुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामहृदयं तस्य शान्त्यार्थे विनियोज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभाविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। ॐ श्री अष्टश्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता। अमृतां सुद्भवो भानुरथी बीजं देवकीनन्दन षष्ठी शक्तिः उद्भवशोनु देव इति परमो मन्त्रः। शङ्काभृन्नन्दगी चक्रीरी कीलकं शाङ्गधन्वा गदाधर इत्यस्त्रं रताङ्गपाणि रक्षोभ्य इति नेत्रं त्रिसामसामग साम्येति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुस्सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं। श्रीमहाविश्वरूपप्रीत्यर्थे सहस्रनामपरायणे विनियोज्ञः। ध्यानं शिरोधन्वत्प्रदेशे शुचिमणि विलासत् सैकते मौक्तिकानां मालक्लुप्तसनस्तस्फटिकमणि निभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपारि विरचितैर्मुक्ता पीयूषवर्षैः आनन्दीना पुण्यादरिनलिनगदा
शङ्कापाणिर्मुकुन्दः भूबाधौ युष्यनाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासो शिरोद्यर्मुखमपि दहनो वा यस्य वास्तेयमब्धिः अन्तस्तं विश्वमूरनरगगो ओहि गन्धर्वदैत्यैः चित्रं रम्येदि तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्येन गम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। मेघश्यामं पीतकौस्तेयवासं श्रीवत्साङ्गं कौस्तुभोहासिराङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानादिभूतये भूपृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रशक्रीदकुण्डलं सपीतवस्त्रसरसीरुहेषिणं सहारवस्तश्चलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं। सायाया पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायतश्याममीकृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यं सहित कृष्णमाश्रये। विश्वं विष्णोर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूधर्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषशाक्तिः क्षेत्रज्ञोत्सर एव च योगो योगाविदां नेता प्रधानपुरुषेश्वरः नरसिंह वपुः श्रीमान् केशव पुरुषोत्तमः सर्वशिवस्तानोर्भूतभव्यभवत्प्रभुः सम्भावो भावनो भक्त प्रभाव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दातरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो महत्प्रभुः विश्वकर्मा मनुस्त्वष्ट स्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रदर्तनः प्रबोधस्त्रिगुप्तां पवित्रं मङ्गलं करम् ईशान प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी गन्वे मेधवी विक्रमक्रमः अनुत्तमो दुरादर्श क्षेत्रज्ञ कृतिरात्मवान् सुरेश शरणं सर्व विश्वाद परमभवः अह संवत्सरो व्याल